ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ॐ सरल संस्कृतगीताश्रवणाय सर्वेषां स्वागतम्। इदानीं वयम् अष्टादशाध्यायं पठामः। गीतायाः अष्टादशाध्याये षष्ठश्लोकपर्यन्तं पठितमस्ति। अत्र विषयः कः? अर्जुनस्य प्रश्नः आसीत्, सन्न्यासस्य तत्त्वमहं ज्ञातुमिच्छामि, एवमेव त्यागस्य तत्त्वमहं ज्ञातुमिच्छामि इति प्रथमश्लोके अर्जुनः पृष्टवान्। कस्मात् कारणात् इत्युक्ते पूर्वग्रन्थे इत्युक्ते सप्तदश अध्यायेषु तत्र तत्र त्यागशब्दस्य प्रयोगः कृतः, सन्न्यासशब्दस्यापि प्रयोगः कृतः, द्वयोः एकस्मिन्नेव अर्थेऽपि प्रयोगः कृतः। सन्न्यास इति शब्दस्य द्वित्रिविधं सन्न्यासः तत्र उक्तमासीत्। उक्तः आसीत् विद्वत्सन्न्यासः इति एकः सन्न्यासः। विद्वत् इत्युक्ते ज्ञानिसन्न्यासः, आत्मज्ञानं प्राप्य सन्न्यस्य कर्माणि त्यजति, विद्वत्सन्न्यासः इति। विविदिशा सन्न्यासः इति अन्यः मार्गः वर्तते। अर्थात ज्ञान प्राप्ति मार्गे स्थित्वा किं कर्माणि संत्यजति, पुनः ज्ञानाभ्यासमपि करोति, वैराग्य अभ्यासमपि करोति इति। अनन्तरं च कर्मयोगी अपि कर्मफलस्य सन्न्यासं करोति, कर्मफलस्य सन्न्यासं करोति इति। सन्न्यास इति शब्दः त्रि प्रकारेण उक्तः। अतः सन्न्यासशब्दस्य तत्त्वं किम्, त्यागशब्दस्य तत्त्वं किम् इति अर्जुनः पृच्छति। अनन्तरं श्रीकृष्णः वदति, सन्न्यासः काम्यानां कर्मणां न्यासम् इति सन्न्यासः इति केचन वदन्ति, सर्वकर्मफलत्यागम् इति केचन वदन्ति इति विकल्पान् उक्तवान्। विकल्पान् इत्युक्ते आल्टर्नेटिव्स् इति उक्तवान्। परन्तु श्रीकृष्णः मम निश्चयम् एतत् इति उक्तवान्। मम निश्चयं किं, निश्चयः कः इत्युक्ते यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् इति। यज्ञदानतपः कर्म न त्याज्यं कार्यमेव तत् इति मे निश्चितं मतिः। अर्थात् यज्ञश्च दानञ्च तपश्च इत्यादीनि करणीयानि एव इत्येव। एतान्यपि तु कर्माणि तदपि षष्ठश्लोके एतानि अपि तु कर्माणि इत्युक्ते एतानि शब्देन अन्यानि कर्माणि न स्वीकरणीयानि, नित्यकर्माणि एव स्वीकरणीयानि। नित्य इत्युक्ते नित्यनैमित्तिककर्माणि एव तत्र गृहीतव्यानि। अत्र एतानि अपि, एतानि इत्युक्ते नित्यानि यज्ञदानतपांसि ईश्वराराधनबुद्ध्या करणीयानि। यज्ञः इत्युक्ते कः अर्थः? यज्ञशब्दस्यापि वयं दृष्टवन्तः। यद्यत् कर्म ईश्वरार्पणबुद्ध्या क्रियते, यद्यत् कर्म चित्तशुद्ध्यर्थं क्रियते, यद्यत् कर्म लोकसङ्ग्रहार्थं क्रियते। लोकसङ्ग्रहार्थम् इत्युक्ते अस्माकं सर्वेषामपि समाजे काश्चित् विधयः, विधि इत्युक्ते किं, ड्यूटीस् इति भवन्ति खलु, अस्माकं धर्मः भवति। अस्माकं सर्वेषामपि भिन्नभिन्नजनानां भिन्नभिन्नरीत्या धर्मः भवति। उदाहरणतया गृहस्थधर्मः अन्यः, सन्न्यासीधर्मः अन्यः, ब्रह्मचारीधर्मः अन्यः, एवमेव ब्राह्मणधर्मः अन्यः, क्षत्रियस्य धर्मः अन्यः इत्येवं सर्वेषां जनानां तेषां वर्णम् अधिकृत्य आश्रित्य, वर्णमाश्रित्य अथवा आश्रममाश्रित्य धर्माः भवन्ति खलु। एवं सर्वेषां गृहस्थानां धर्मः कः इत्युक्ते सर्वेषां गृहस्थानां पञ्चमहायज्ञाः सः धर्मः। एवमेव श्रौतं कर्म स्मार्तं कर्म इति वदन्ति खलु। स्मार्तं कर्म इत्युक्ते देवतार्चनम् इत्यादिकम् अस्ति। सन्ध्यावन्दनमपि श्रौतकर्म एव। श्रौतम् इत्युक्ते श्रुतिषु उक्तं कर्म एव। श्रुतिषु पञ्चमहायज्ञाः उक्ताः। एवमेव सन्ध्यावन्दनम्, अहरः सन्ध्याम् उपासीत इत्येवं सन्ध्योपासनमपि तत्र उक्तम्। स्मार्तकर्म इत्युक्ते स्मृतिषु किमपि व्रतविधानं वा, वरलक्ष्मीव्रतविधानं, गणपतिव्रतविधानम् इत्येवं व्रतानि अपि उक्तानि खलु। एतानि सर्वाण्यपि चित्तशुद्ध्यर्थं करणीयान्येव। अस्मात् कारणात् इत्युक्ते तत्र किमपि भोजनादिदानं वर्तते। अन्येषां जनानां किञ्चित् सहायार्थम् इति तत्र विषयः अस्ति यज्ञः। एवमेव दानञ्च, दानमित्युक्ते किं, सत्पात्रेभ्यः यद्दीयते, सत्पात्रेभ्यः दानञ्च अनुपकारिणे इत्यपि
सप्तदशाध्याये उक्तमासीत् खलु दानं दीयते अनुपकारिणे देशे काले च पात्रे च इति उक्तवान् खलु श्रीकृष्णः। अतः देशे काले च पात्रे च अनुपकारिणे यत् दीयते तदेव उत्तमं दानमिति। एवमेव यज्ञो दानं तपः। तपश्शब्देन किं स्वीकर्तव्यम् इत्युक्ते तपश्शब्देन स्वाध्यायः इति उक्तवन्तः। तपश्शब्देन स्वाध्यायः अर्थात् यद्यपि अहं वेदस्य कण्ठस्थीकरणं न करोमि, अस्माकं वेदः उदाहरणतया यजुर्वेदः इति यजुःशाखाध्यायी इति अहं सर्वदा अनुदिनं वदामि सन्ध्यावन्दनसमये यजुःशाखाध्यायी सो अण्ड् सो शर्मा अहं भो विवादये इति। एवं यद्यपि अहं यजुर्वेदस्य कण्ठस्थीकरणं न करोमि तथापि यजुर्वेदे किमस्ति इति ज्ञातव्यं भवति। यत्किञ्चित् तत्र यजुर्वेदस्थानां उपनिषदां किम् अध्ययनं करणीयम्। उपनिषत्सु किमस्ति, उपनिषत् सारभूतेन यदुक्तं सारभूततया यदुक्तं अर्थात् भगवद्गीतायां किमस्ति इति यत्किञ्चित् ज्ञातव्यम्। कश्चित् कस्यचित् गुरोः समीपं गन्तव्यं, गुरोः समीपं गत्वा यत्किञ्चित् संस्कृतमपि अध्येतव्यमस्ति। यत्किञ्चित् संस्कृतम् अधीते चेत् तत्र वस्तुज्ञानं वस्तुतत्त्वं सम्यक् अवगम्यते। यावत् अस्माकं भाषायाः समृद्धिः भवति, भाषायां समृद्धिः भवति, तावत् अस्माकम् अवगमनमपि सम्यक् भवति। The more you have, the more you, I mean, read this, study the Bhashyam, etc., the more is, the better is your understanding. एवं यदि अहं केवलम् आङ्ग्लभाषायां पठामि, आङ्ग्लभाषायामेव शृणोमि, तदानीं किं भवति, यत्किञ्चित् भवति एव, यत्किञ्चित् लाभः भवेदेव। तथापि यदि वयं संस्कृतस्यापि किञ्चित् अध्ययनं कुर्मः, संस्कृताध्ययनं कृत्वा किञ्चित् शब्दानां तत्र अर्थः कः, शब्दानां तत्त्वं किम् इति वयं जानीमः चेत् तत्र यथा काव्यानां पठने काव्यानन्दः इति भवति, अस्माकं वेदान्तशास्त्रे अपि वेदान्तानन्दः अपि किञ्चिदिव अनुभवितुं शक्नुमः वयम्। एवं यज्ञः दानः तपः इत्युक्ते स्वाध्याय एव तपः इति, स्वाध्यायः। अत्र किमपि वाक्यमपि वर्तते कुत्र इत्युक्ते शङ्करानन्दव्याख्यायाम् एकं वाक्यं वर्तते, तपो हि स्वाध्यायः इति। तपो हि स्वाध्यायः। वानप्रस्थः अरण्यं गत्वा तपः आचरति, सन्यासी अपि तपः आचरति, परन्तु गृहस्थस्य तपः कः इत्युक्ते तपः किम् इत्युक्ते गृहस्थस्य तपः अध्ययनमेव। भारतं वा रामायणं वा भगवद्गीतां वा एतादृशानां ग्रन्थानाम् अध्ययनमेव अस्माकं स्वाध्यायः इति अत्र विषयः। एवं श्रीकृष्णः किम् उक्तवान्, सङ्गं त्यक्त्वा फलानि च इति उक्तवान्। अर्थात् नित्यकर्माणि अपि सङ्गं त्यक्त्वा फलानि करणीयानि इत्युक्ते तत्र कः अर्थः, नित्यकर्मणामपि तत्र फलमस्ति इत्येव अर्थः खलु। नित्यकर्माणि सङ्गं त्यक्त्वा कर्मफलं त्यक्त्वा करणीयानि इति वदति चेत् अर्थः कः, अर्थः तत्र इन्फरेन्स् किं भवति, अनुमानरूपेण किं प्राप्नुमः, अनुमितिः, अनुमानप्रमाणेन यत् ज्ञायते तत् अनुमितिः इति खलु। अनुमितिः का इत्युक्ते किम्, अनुमितिः का इत्युक्ते नित्यकर्मणामपि फलं वर्तते इत्येव। अनन्तरं च इदानीं सप्तमश्लोकः इदानीं पठनीयः। श्रीनिवास कृपया पठतु। अत्र पूर्वं किम् उक्तवान्, तत्र किं तत् त्यागः त्रिविधः सम्प्रकीर्तितः, त्यागो हि पुरुषव्याघ्रः त्रिविधः सम्प्रकीर्तितः। अस्माकं नित्यकर्मणां त्यागः त्रिविधः इति उक्तवान् खलु। एवं त्रिविधः सन्न्यासः, त्रिविधः त्यागः कीदृशः इति इदानीं द्रष्टव्यम् अस्माभिः। श्रीनिवासः पठतु। तथैव आचार्य। नियतस्य सन्न्यासः कर्मणो नोपपद्यते, मोहात् तस्य परित्यागस्तामसः परिकीर्तितः। नियतस्य तु सन्न्यासः कर्मणः न उपपद्यते। एतावत् पर्यन्तम् एकं वाक्यम्। अर्थात्
नियतस्य कर्मणः सन्न्यासः इति नियतस्य षष्ठी एकवचनं कर्मणः षष्ठी एकवचनं नियतस्य कर्मणः सन्न्यासः न उपपद्यते तु इत्युक्ते आन् द अदर् हैण्ड् इति खलु अत्र पूर्वश्लोके मम मतम् एतत् इति उक्तवान् अनन्तरं पुनः अपि स्पष्टीकरणार्थं नियतस्य सन्न्यासः नियतस्य कर्मणः सन्न्यासः न उपपद्यते न युक्तं भवति न सन्न्यासः न युक्तः भवति इत्येवम् अनन्तरं च मोहात् तस्य परित्यागः तामसः परिकीर्तितः मोहात् तस्य कर्मणः परित्यागः मोहवशात् अर्थात अज्ञानवशात् तस्य कर्मणः अर्थात नित्यकर्मणः परित्यागः तामसः इति परिकीर्तितः इत्युक्ते अस्माकं सर्वेषु ग्रन्थेषु एवमेव उक्तः इति अत्र विषयः अत्र अत्र कस्य प्रसक्तिः अस्मिन् श्लोके ज्ञानिनः प्रसक्तिः नास्ति अत्र ज्ञानिनां प्रसक्तिः नास्त्येव अत्र इदानीं प्रसक्तिः केवलम् अर्जुनस्य विषये यः मुमुक्षुः अस्ति यः अनात्मज्ञः एतावत्पर्यन्तम् आत्मज्ञानं न प्राप्तवान् आत्मज्ञाने ऋषिः अपि न कृतः अत एव अस्मादृशैः सर्वैरपि अथवा अस्मादृशानां सर्वेषामपि ये जनाः मुमुक्षवः ये जनाः किञ्चित् उत्तममार्गे स्थिताः ये जनाः अनात्मज्ञाः इत्येवम् अत्र अस्माकमेव प्रसक्तिः अत्र नियतस्य इत्युक्ते नित्यस्य नित्यकर्मणः नित्य इत्युक्ते नैमित्तिकमपि स्वीकरणीयमेव नित्यस्य कर्मणः यथा मया उक्तम् इदानीं सर्वेषां जनानां भिन्नभिन्नरूपेण अस्माकं कर्म भवति खलु क्षत्रियस्य कर्म नियतं कर्म इत्युक्ते युद्धमपि नित्यं कर्म एव क्षत्रियस्य युद्धं कस्मात् कारणात् इत्युक्ते लोकसंग्रहार्थम् अथवा दुर्जनानां निग्रहणार्थं लोक जनानां सन्मार्गे स्थापनार्थम् इत्यादि राजधर्माः सन्ति खलु राजधर्माः सन्ति ते धर्माः अपि नित्यकर्म एव क्षत्रियाणां विषये नियतस्य सन्न्यासः किं काम्यकर्मणः सन्न्यासः उपपद्यते कस्मात् कारणात् इत्युक्ते काम्यकर्माणि सर्वाणि अपि बन्धकानि एव परन्तु नित्यकर्माणि बन्धकानि न भवन्ति नित्यकर्माणि बन्धकानि न भवन्ति इति अत्र विषयः कर्मणः न उपपद्यते अत्र आनन्दगिरि व्याख्यायाम् अस्ति नित्यकर्म कस्मात् कारणात् न त्यक्तव्यः इत्युक्ते नित्यकर्म उपजीव्यापेक्षितम् इति उक्तवान् इति वदन्ति ते आनन्दगिरेः अपि व्याख्या वर्तते खलु शङ्करभाष्यस्य अनुसारिणी व्याख्या वर्तते नित्यकर्मणाम् अवश्यकर्तव्यत्वम् उक्तम् उपजीव्यापेक्षितम् इति ते लिखन्ति उपजीव्य इत्युक्ते उपजीविनः डिपेण्डेण्ट्स् उपजीवि अपेक्षितम् उपजीवि इत्युक्ते के उपजीविनः गृहस्थः अस्ति गृहस्थस्य धर्मः कः ब्रह्मचारिभ्यः भोजनं दातव्यम् एवमेव सन्यासिभ्यः भोजनं दातव्यम् सन्यासिनः ब्रह्मचारिणः उपजीविनः भवन्ति अथवा उपजीव्याः न उपजीविनः भवन्ति एवम् उपजीवि इत्युक्ते डिपेण्डेण्ट्स् उपजीविनः भवन्ति यथा इदानीम् अस्माकं फार्मर् प्रैम् मिनिस्टर् वदन् आसीत् अस्माकं सर्वकारस्य धनं यदस्ति अथवा सर्वकारस्य यत् धनं वर्तते तत्र मैनारिटीस् जनानामेव प्रथमं भोज्यं तेषामेव इति उक्तवान् खलु एवं गृहस्थस्य विषये अपि प्रथमं भोज्यं प्रथम अधिकारः कस्य भवति इत्युक्ते ब्रह्मचारिणः भवति एवमेव सन्यासस्य भवति सन्यासिनः भवति एवम् अस्ति व्यवस्था अत एव नियतस्य कर्मणः सन्यासः न उपपद्यते न युक्तः भवति मोहात् इत्युक्ते अज्ञानवशात् तस्य परित्यागः यदि अज्ञानवशात् अहं नित्यकर्मणः नैमित्तिककर्मणां परित्यागं करोमि अज्ञानं नाम किं कर्तव्यं किं न कर्तव्यम् इति ज्ञानं न भवति कर्तव्य अविवेकः
कर्तव्य-अकर्तव्यविषये अविवेकी भवति मनुष्यः। एवं मोहात् तस्य परित्यागः। तामसः, तामसः इत्युक्ते तमोगुणेन प्रयुक्तः। तमोगुणेन प्रयुक्तः, तमोगुणस्य धर्मः एव खलु, लक्षणमेव खलु। तमोगुणस्य लक्षणं किम् इत्युक्ते सः किमपि सः स्वबुद्ध्या न चिन्तयति, स्वबुद्ध्या किमपि न चिन्तयति, अन्यैः यदुक्तं तदेव करोति, अथवा मूढग्राहेण यत् स्वीकरोति। मूढग्राहेण इत्युक्ते फण्डमेण्टलिस्ट् इतिवत् मूढग्राहेण यत् स्वीकरोति, इन् फूल् हार्डी मैनर्। मूढग्राहेण इत्युक्ते फूल् हार्डी मैनर्, किमपि विश्वासं स्वीकृत्य इदमेव सत्यम्, इदमेव सत्यम्, एतदेव सत्यम्, एतदेव सत्यम् इति सः सर्वान् हन्तुमपि उद्युक्तो भवति। ते तामसाः इति। एवं तमोगुणेन प्रयुक्तः सन्न्यासः तामसः सन्न्यासः इति परिकीर्तितः इति अत्र। अनन्तरश्लोकं पठतु श्रीनिवास। राजस। तथैव आचार्य। दुःखमित्येव यत्कर्म कायक्लेशभयान् त्यजेत् स कृत्वा राजसं त्यागं नैव त्यागफलं लभेत्। उत्तमम्। अस्मिन् श्लोके, पूर्वश्लोके मोहवशात् कर्म त्यजति। इदानीं एतत् कार्यं क्लेशाय भवति। किं यज्ञः कथं कर्तुं शक्यते, दानम् इत्युक्ते मम बेङ्क् बेलेन्स् न्यूनं भवति इति क्लेशः भवति। एव मनसः क्लेशः भवति, अथवा अत्र कायक्लेशः इत्येव श्रीकृष्णः वदति। प्रायः मनः क्लेशः अपि स्वीकरणीयः इति मन्ये। दुःखम् इति एव यत् कर्म, यदि पदविभागं पश्यामः चेत्, दुःखम् इति एव यत् कर्म कायक्लेशभयात् इति एक एव शब्दः। कायक्लेशभयात् इत्येव एतत्पर्यन्तं। कायक्लेशः इत्युक्ते कायस्य क्लेशः, कायक्लेशः अर्थात् कायः इत्युक्ते शरीरमेव, कायः इत्युक्ते शरीरमेव, शरीरस्य क्लेशः भवेत् इति। कायक्लेशभयात्, कायक्लेशः भवति इति कारणात् तस्य भयमस्ति। कायक्लेशभयात्, कायक्लेशभयात् यः त्यजेत् सः कृत्वा राजसं त्यागं न एव, नैव, न एव त्यागफलं, त्यागफलम् इत्युक्ते त्यागस्य फलं, त्यागस्य फलं न एव लभेत्, न प्राप्नुयात्, न प्राप्नोति इति। एवं दुःखमित्येव, अत्र मोहः नास्ति, परन्तु दुःखाय भवति, क्लेशाय भवति, शरीरस्य क्लेशाय भवति। यथा इदानीम् अस्माकं वयं पश्यामः, अद्यैव मया न्यूस् पेपर् मध्ये दृष्टमासीत्, केषुचित् राज्येषु केवलं 50% जनाः मतदानम् इत्युक्ते वोट्, कास्टिङ्ग् देर् वोट् इति वदामः खलु, किञ्चिदिव 57% इत्येवं तत्र वोटिङ्ग् पर्सेण्टेज् आसीत्। अस्माकं निर्वाचनम् इति वदामः खलु, निर्वाचनम् इत्युक्ते अयं राजा भवतु इति वयं सर्वे वदामः। वोट् इति शब्दस्य अर्थः कः? अयं महाशयः राजा भवतु। राजा इत्युक्ते राजा इति न, प्रैम् मिनिस्टर् वा किमपि वा भवतु इति। तदपि एतदपि नियतं कर्म एव अस्माकम्। इदानीन्तनकाले वयं पञ्चमहायज्ञादीन् न कुर्मः, किमपि अन्यत् न कुर्मः। केवलं निर्वाचनं प्रथमम् अस्माकं धर्मः भवति। निर्वाचनम् इत्युक्ते वोट्, कास्टिङ्ग् अवर् वोट्। यथा महाभारतं वदति, महाभारते शान्तिपर्वणि एकः श्लोकः वर्तते। मया शान्तिपर्वात् इदमेव एकं श्लोकं लिखितवान् अस्मि अत्र। शान्तिपर्वस्य श्लोकः। तत्र श्लोकः एवमस्ति: राजानं प्रथमं विन्देत्, ततो भार्यां ततो धनम्। राजानम् इति द्वितीय एकवचनं। प्रथमं विन्देत्, विन्देत् इत्युक्ते जानीयात् इति, अथवा निश्चिनुयात्, चिनुयात् इति, अथवा वोट् कास्टिङ्ग् इत्येव। राजानं प्रथमं चिनुयात्, यु सेलेक्ट् ए किङ्ग्, गुड् किङ्ग् फस्ट् इति। राजानं प्रथमं विन्देत्, ततो भार्यां ततो धनम्, अनन्तरमेव भार्या, अनन्तरमेव धनं। राजनि असति, यदि राजन्यसति लोकस्य, यदि उत्तमः राजा नास्ति चेत्, राजनि इति सप्तमी एकवचनं पुनः, राजनि असति, राजनि असति लोकस्य, यदि लोकस्य राजा, उत्तमः राजा न वर्तते चेत् कुतो भार्या कुतो धनम् इति।
अस्माकं भार्यायाः रक्षणमपि नास्ति, अस्माकं धनस्य रक्षणमपि नास्ति, अस्माकं प्राणानां रक्षणमपि नास्ति। यः राजः अस्माकं प्राण मन धनानि प्राणमनधनानि रक्षितुं शक्नुयात् तस्मै वोट् दातव्यं खलु। परन्तु वयं न गच्छामः, बहिः न गच्छामः एव। तूष्णीं तस्य भजनं कुर्मः, ओ अयम् उत्तमः इति तूष्णीं तस्य भजनमण्डली इति वदामः खलु। इदानीन्तनकाले भजनमण्डली मध्ये स्थातुं वयं सर्वेपि सन्नद्धाः। परन्तु बहिः गत्वा वोट् दातुम् अस्माकं कायक्लेशभयः भवति। एवम् अस्ति अस्माकं मौढ्यम् अथवा मूर्खत्वम्। एतादृशाः जनाः स कृत्वा राजसं त्यागम्। एते जनाः कीदृशाः मूर्खाः एव। एतत् सर्वमपि राजसं त्यागम्। यदि अर्जुनः युद्धं न करोति इदानीं तत् प्रायः प्रायः मोहादपि अयम् इदं युद्धं किं धर्म्यं नास्ति, इदं युद्धं धर्म्यं नास्ति, धर्म्यः सङ्ग्रामः नास्ति, पापाय भवति इति सः चिन्तयति चेत् मोहः एव। कायक्लेशभयात् एवं एतेषां सर्वेषां पुरतः स्थित्वा एवं युद्धं करणमित्युक्ते क्लेशाय एव भवति इति त्यजति चेत् स त्यागः राजसत्यागः भवति। अर्जुनस्य विषये प्रायः द्वौ अपि स्तः। राजसत्यागः अपि वर्तते, तामसत्यागः अपि वर्तते। इदानीं अर्जुनः तस्मात् तां भावनान् परित्यज्य, तां भावनान् पूर्वभावनां परित्यज्य इदानीं सात्विकभावनायाम् इदानीम् अर्जुनः प्रविशन् अस्ति। अग्रे वयं द्रक्ष्यामः सात्विकभावनायाम् अथवा सात्विक किं चिन्तने इदानीं प्रविशन् अस्ति इदानीम् अर्जुनः। एवं दुःखमित्येव यत्कर्म, दुःखम् इति दुःखाय भवति अथवा दुःखरूपमिति अथवा दुःखरूपं भवति कायक्लेशभयात् इत्युक्ते शरीरे प्रीतिः वर्तते। कस्मात् कारणात् तत्र गत्वा आतपे स्थातव्यं। यदि वोट् दातव्यं चेत् बहिः गत्वा अस्मिन् ग्रीष्मकाले आतपे स्थातव्यं, तत्र क्यू मध्ये स्थातव्यं, क्लेशाय भवति इत्येवं। गृहे कः पाकं कुर्यात् इत्येवम्, अथवा किमपि अन्यत् क्लेशः, अन्यः क्लेशः। एवं कायक्लेशभयात् त्यजेत् सः राजसं त्यागं कृत्वा नैव त्यागफलं लभेत्। त्यागफलं नाम किं? चित्तशुद्धिं, चित्तशुद्धिः एव त्यागफलं। चित्तशुद्धिद्वारेण एव ज्ञानप्राप्तिः खलु। शङ्कराचार्याः सर्वदा लिखन्ति चित्तशुद्धि ज्ञानप्राप्ति मोक्ष इति। चित्तशुद्धि अनन्तरमेव ज्ञानप्राप्तिः, न केवलं चित्तशुद्ध्या ज्ञानप्राप्तिः। चित्तशुद्ध्यनन्तरं ज्ञानकक्षायां प्रविश्य श्रवणादिकं कृत्वा ज्ञानं प्राप्य तदनन्तरमेव मोक्षं प्राप्नोति इति तत्र क्रमः वर्तते। एवं त्यागफलं न लभेत्। प्रत्युत मीन्स् instead of it, on the other hand किं प्राप्नोति इत्युक्ते प्रत्यवायफलमेव प्राप्नोति, प्रत्यवायरूपेण नरकमेव प्राप्नोति इति अत्र विषयः। सर्वे गीता तत्र शान्तिपर्वे अन्यत् वाक्यमपि वर्तते। अन्यत् वाक्यं किम् इत्युक्ते सर्वे धर्मा राजधर्मप्रधानाः इति। सर्वे धर्माः राजधर्मप्रधानाः इति। यदि उत्तमः राजा वर्तते चेदेव अस्माकं धर्मः अपि परिरक्षितः भवति। यदि उत्तमः राजा नास्ति चेत् मम धर्मः अपि रक्षितः न भवेत्। यदि अहं गृहे स्थित्वा स्वेच्छया किमपि देवतार्चनं कर्तुम् इच्छामि इति चिन्तयतु। मम गृहे एव स्थित्वा अहं बहिः न गच्छामि, मम गृहे एव स्थित्वा देवतार्चनं कर्तुम् इच्छामि। कश्चन आततायी मम गृहं प्रविश्य किं कर्तुं शक्नोति? मां मां भीषयित्वा त्वया एतदर्चनं न करणीयं, मम धर्मस्य विरुद्धमस्ति एतत्, मम धर्मस्य विरुद्धं त्वं करोषि, एतत् न करणीयम् इति कश्चित् वक्तुं शक्नोति। एवं भवति यदि राजा न उत्तमः न भवति चेत्। दुर्बलस्य बलं राजा इति। वयं सर्वेपि दुर्बलाः, तथापि राज्ञस्य किं राजा कथं बलं प्राप्नोति इत्युक्ते अस्माकं वोट् वशादेव सः बलं प्राप्नोति। यदि अस्माकं वोट् न भवति चेत् सः बलं कथं प्राप्नुयात्? एवं वयमपि अस्माभिरपि अस्माकं कर्तव्यमत्र ज्ञातव्यम्। अद्य श्लोकद्वयं वा श्लोकत्रयं वा यत् वयं पठामः तस्मिन् श्लोकद्वये अथवा श्लोकत्रये
अयमेव विषयः इति मम मनसि भाति। प्रभाते न्यूस् पेपर् अथवा वार्तापत्रिकां दृष्ट्वा मम मनसि अपि किञ्चित् खेदः, मम मनसि अपि अहमपि खिन्नः जातः। अत एव अहम् एतत् सर्वमपि वदामि। अनन्तरश्लोकं पठतु श्रीनिवास। तथैव च कार्यमित्येव। कार्यमित्येव यत्कर्म नियतं क्रियते अर्जुन सङ्गं त्यक्त्वा फलं चैव सत्यागः सात्विको मतः। उत्तमम्। कार्यम् इति एव यत् कर्म नियतं क्रियते अर्जुन। हे अर्जुन, यत् कर्म कार्यम् इति एव, कार्यम् इति एव यत् कर्म नियतम् इत्युक्ते नियतं कर्म यत् क्रियते कथं पुनः कथं सङ्गं त्यक्त्वा क्रियते, फलं त्यक्त्वा क्रियते, सः त्यागः सात्विकः मतः इति। सङ्गं त्यक्त्वा यत् कर्म क्रियते, एवमेव फलं त्यक्त्वा, फलं च एव त्यक्त्वा यत् क्रियते, सः त्यागः सात्विकः मतः इत्युक्ते मम अभिप्रायः इति। अत्र सङ्गं त्यक्त्वा फलं चैव इत्यत्र शङ्कराचार्याणां भाष्ये पुनः द्वितीयवारं पुनः शङ्कराचार्याः लिखन्ति किं नित्यकर्माणि सङ्गं त्यक्त्वा फलं त्यक्त्वा करणीयानि इति यदा श्रीकृष्णः वदति तदानीं श्रीकृष्णस्य अभिप्रायः अयं। कः अभिप्रायः इत्युक्ते नित्यकर्मणामपि फलमस्ति इति श्रीकृष्णस्य अभिप्रायः। अथवा इत्यपि ते लिखन्ति, शङ्कराचार्याः एवमपि लिखन्ति, परन्तु श्रुतिषु नित्यकर्मणां फलं नोक्तं खलु। श्रुतिषु नित्यकर्मणां फलं नोक्तम्। अतः श्रुतेः अपि समर्थनं करणीयं शङ्कराचार्यैः। अत एव ते लिखन्ति अथवा इति। अथवा जनाः, सामान्याः जनाः किं चिन्तयन्ति, कल्पयन्ति, नित्यकर्मणामपि फलमस्ति, प्रत्यवायपरिहाररूपफलं वर्तते, प्रत्यवायस्य परिहारः भविष्यति इति ते कल्पयन्ति। प्रत्यवायः इत्युक्ते नेगेटिव् रिसल्ट्। यदि न करोमि चेत् नेगेटिव् मार्किङ्ग् वत् प्रत्यवायपरिहारः भवति नित्यकर्मभिः इति कल्पयन्ति सामान्याः जनाः, अज्ञाः इति भावयित्वा इति कल्पयित्वा इति ते लिखन्ति। किं फलं प्रत्यवायपरिहाररूपफलमस्ति इति अज्ञानी कल्पयति, अत एव सा कल्पनापि निराकरणीया इति। सा कल्पनापि इदानीं निवारणीया, अत एव फलं त्यक्त्वा इत्युक्तमिति ते लिखन्ति। श्रीकृष्णस्य अभिप्रायः अयम् इत्यपि वदन्ति, परन्तु श्रुतिषु न उक्तं खलु। श्रुतिषु न उक्तं, तथापि मनुष्याः, सामान्याः जनाः एवं चिन्तयन्ति। अत एव तां कल्पनाम् अपि निवारयितुं श्रीकृष्णः एवं वदति इति अत्र शङ्कराचार्याणां भाष्ये वयं द्रष्टुं शक्नुमः। कार्यम् इति एव यत् कर्म नियतं कर्म नित्यकर्म कर्म कस्मात् कारणात् इत्युक्ते यथा इदानीमेव अस्माभिः चर्चितं, लोकसङ्ग्रहार्थमेव, लोकसङ्ग्रहदृष्ट्या करणीयमेव। अत्र अर्जुनस्य विषये कः कर्म, किं कर्म इत्युक्ते अर्जुनस्य विषये युद्धं करणीयम् अर्जुनेन। युद्धं कस्मात् कारणात् युद्धं करणीयम् इत्युक्ते धर्मस्य स्थापनार्थम्, आततायिनां दण्डनार्थं। दुर्योधनादयः आततायिनः खलु, तेषां निग्रहणार्थं युद्धं करणीयमेव। एवम् अनन्तरं च सङ्गं त्यक्त्वा फलं चैव सः त्यागः सात्विको मतः। अत्र मधुसूदनव्याख्यायाम् एकम् उत्तमं वाक्यं वर्तते। मधुसूदनसरस्वत्याः व्याख्यायाम् अत्र नित्यकर्मणां फलविषये, नित्यकर्माणि कुर्मः, नित्यकर्माणि फलभावनां विहाय, फलकाङ्क्षां विहाय अपि कुर्मः, तथापि किमपि उत्तमं फलं भवति एव इति ते लिखन्ति। अत्र आपस्तम्भ धर्मसूत्राणि सन्ति खलु। आपस्तम्भसूत्रेषु एकं वाक्यं वर्तते, आम्रे फलार्थे निर्मिते। अत्र आम्रवृक्षस्य आरोपणं कश्चित् कृतवान्। वृक्षस्य आम्रवृक्षस्य आरोपणं कृतवान्। आम्रवृक्षः यदा वर्तते तदानीं किं भवति, न केवलं फलं ददाति अपि तु छायां ददाति, उत्तम छायां ददाति। न केवलं छायां ददाति अपि तु गन्धमपि ददाति। स एव तदेव सूत्रे वर्तते, आम्रे फलार्थे निर्मिते छाया गन्धौ अपि, छाया अपि गन्धः अपि, छाया गन्धौ इति, गन्धः इति छाया गन्धौ इति द्विवचनं। छाया गन्धौ अपि अनुवर्तेते। यदा आम्रवृक्षः वर्धते तदानीं न केवलं फलति अपि तु छायां ददाति,
किं गन्धमपि सुगन्धमपि ददाति इति। सुगन्धी भवति खलु, यदा अमरवृक्षस्य छायायां वयम् उपविष्टाः भवामः, तदानीं किं तत्र सुगन्धः अपि भवति इति। एवं यथा आम्रे फले निर्मिते छायागन्धावपि अनुत्पद्यन्ते, धर्मं चर्यमाणं अर्थाः अनुत्पद्यन्ते। धर्मं चर्यमाणं, यदा वयं धर्मं चरामः, धर्मं चर इति वाक्यं वर्तते खलु। एवं यदा यदा धर्मं चर्यमाणं धर्मं चर्यमाणम् अर्थाः अनुत्पद्यन्ते। अर्थाः इत्युक्ते अन्य बेनिफिट्स् इति वक्तुं शक्नुमः आङ्ग्लभाषायाम्। अर्थाः अनुत्पद्यन्ते इत्युक्ते दे सैमल्टेनियस्लि आनुषङ्गिकं फलम् इति वदन्ति। आनुषङ्गिकं फलम्, इन्सिडेण्टल् बेनिफिट् इति। आनुषङ्गिकं फलम् इत्युक्ते इन्सिडेण्टल् बेनिफिट् इति। एक्साक्ट् ट्रान्स्लेशन् एवमेव भवति। वयं किमपि कर्म कुर्मः, तत्र कर्मणः उद्देशः एकः भवति, परन्तु इन्सिडेण्टल् बेनिफिट् अपि अन्यः भवति इत्येवम्। धर्मं चर्यमाणम् अर्थाः अनुत्पद्यन्ते इति यत्र वाक्यं वर्तते, आनुषङ्गिकफलं वर्तते इति मधुसूदनसरस्वती आचार्याः लिखन्ति। यदा नित्यकर्माणि कुर्मः वयम्, आनुषङ्गिकफलमपि वर्तते। धर्मेण पापम् अपनुदति इति वाक्यं वर्तते। धर्मेण पापम् अपनुदति मनुष्यः इति। अर्थात् यदा वयं नित्यकर्माणि उत्तमरीत्या कुर्मः, तदानीम् अस्माकं कल्पनां विना अथवा कल्पनाम् अनपेक्ष्य अस्माकं पापानां क्षयः अपि जायते इति तत्र फलं वर्तते इति शास्त्रं वदति। धर्मेण मनुष्यः पापम् अपनुदति इत्येवम्। अत्र त्रयः श्लोकाः अद्य पठिताः। एतावत्पर्यन्तं काचित् शङ्का वर्तते वा? कश्चित् प्रश्नः? धन्यवादः आचार्य। प्रश्नः नास्ति आचार्य। तत्र श्लोकत्रयं पठितम्। इदानीं विरमामः। हरिः ओं तत्सत्।